आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्राप्रदायकः अशोकावनिकाचेता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेना सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजाताद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकाय सर्वरोगहरप्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यश्चातुराननः कुमारः ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानाशिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकप्राज्ञो रामदूता प्रतापवान् वानरकेसरीसुता सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्तो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाकः सुग्रीवसचिवो धीरा शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डा मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावरणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्माहात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगिरामा कथालोला सीतान्वेषणपण्डितः वज्रदंश्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्राहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंहासी शरपञ्जरभेदकः दशबाहुर्लोर्कपूज्यो जाम्बवृत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेच्चनुयात् नित्यं सर्वान् कामान् अवाप्नुयात्।